சுவாமி ராமானுஜரையே தமக்கு தெய்வமாக கொண்டு வாழ்ந்த பெரியவரான சுவாமி வடுக நம்பி இயத்தின ஸ்ரீ ராமானுஜ அஷ்டோத்தர சதநாம ஸ்தோத்திரம். ஸ்ரீராமானுஜ யோகீந்திர க்ஷீர கைங்கர்யசாலினே நமோ வட்டுகபூர்ணாய மகனீய குணாப்தயே. ராமானுஜः புஷ்கராக்ஷः யதீந்திரः கருணாகரः காந்திமத்யாத்மஜ ஸ்ரீமான் லீலாமானுஷ விக்ரஹः சர்வசாஸ்திரார்த்ததத்வஜ்ஞः சர்வஜ்ஞः சஜ்ஜனப்ரியः நாராயண கிருபாபாத்ரம் ஸ்ரீபூதபுரநாயகः அனகோ பக்தமந்தாரः கேசவானந்தவர்தனः காஞ்சீபூர்ணப்ரியசகः பிரணதார்த்திவிநாசனः புண்ணியசங்கீர்த்தனः புண்ணியः பிரம்மராக்ஷசமோச்சகः யாதவாபாதிதா பார்த்தவிருக்ஷச்சேதகுட்டாரகः அமோகோ லக்ஷ்மணமுனிः शारदाशोकनाशनः निरन्तरजनाज्ञाननिर्मोचनविचक्षणः वेदान्तद्वयसारज्ञः वरदायाम्बुदायकः पराभिप्रायतत्त्वज्ञः यामुनाङ्गुलिमोचकः देवराजकृपालब्ध षड्वाक्यार्थमहोदधिः पूर्णार्यलब्धसन्मन्त्रः शौरिपादाब्जषट्पदः त्रिदण्डधारी ब्रह्मज्ञः ब्रह्मज्ञानपरायणः रङ्गेशकैङ्कर्यरतः विभूतिद्वयनायकः गोष्ठीपूर्णकृपालब्ध मन्त्रराजप्रकाशकः वररङ्गानुकम्पात् द्राविडाम्नाय पारगः मालाधरार्य सुज्ञात द्रविडाम्नाय तत्त्वधीः चतुस्सप्ततिशिष्याढ्यः पञ्चाचार्यपदाश्रयः प्रपीतविषतीर्थाम्भः प्रकटीकृतवैभवः प्रणतार्तिहराचार्य दत्तभिक्षैकभोजनः पवित्रीकृतकूरेशः भागिनेयत्रिदण्डकः कूरेशदाशरथ्यादि चरमार्थप्रदायकः रङ्गेश वेङ्कटेशादि प्रकटीकृतवैभवः देवराजार्चनरतः मूकमुक्तिप्रदायकः यज्ञमूर्तिप्रतिष्ठाता मन्त्रदो धरणीधरः वरदाचार्य सद्भक्तः यज्ञेशार्तिविनाशकः अनन्ताभीष्टफलदः विठ्ठलेन्द्रप्रपूजितः श्रीशैलपूर्णकरुणालब्ध रामायणार्थकः प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः व्याससूत्रार्थतत्त्वज्ञः बोधायनमतानुगः श्रीभाष्यादिमहाग्रन्थकारकः कलिनाशनः अद्वैतमतविच्छेत्ता विशिष्टाद्वैतपारगः कुरङ्गनगरी पूर्णमन्त्ररत्नोपदेशकः विनाशिताखिलमतः शेषीकृतरमापतिः पुत्रीकृतशठारातिः शठारात्युर्णमोचकः भाषादत्तहयग्रीवः भाष्यकारो महायशाः पवित्रीकृतभूभागः कूर्मनाथप्रकाशकः श्रीवेङ्कटाचलाधीश शङ्खचक्रप्रदायकः श्रीवेङ्कटेशश्वशुरः श्रीरमासखदेशिकः कृपामात्रप्रसन्नार्यः गोपिकामोक्षदायकः। समीचीनार्यसच्छिष्यः सत्कृतो वैष्णवप्रियः। कृमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः। अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः। श्रीभक्तग्रामपूर्णेशः विष्णुवर्धनरक्षकः। बौद्धध्वान्तसहस्रांशुः शेषरूपप्रदर्शकः। नगरीकृतवेदाद्रिः दिल्लीश्वरसमर्चितः। नारायणप्रतिष्ठाता सम्पत्पुत्रविमोचकः। सम्पत्कुमारजनकः साधुलोकशिखामणिः। सुप्रतिष्ठितगोविन्दराजः पूर्णमनोरथः। गोदाग्रजो दिग्विजेता गोदाभीष्टप्रपूरकः। सर्वसंशयविच्छेत्ता विष्णुलोकप्रदायकः। अव्याहतमहद्वर्मा यतिराजो जगद्गुरुः। एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयाद्वापि सर्वान् कामानवाप्नुयात्। यदान्ध्रपूर्णेन महात्मनेदं स्तोत्रं कृतं सर्वजनावनाय। तज्जीवभूतं भुवि वैष्णवानां बभूव रामानुजमानसानाम्। इति श्री रामानुज अष्टोत्तरशतनामस्तोत्रं समाप्तम्। சுவாமி ராமானுஜரையே தமக்கு தெய்வமாக கொண்டு வாழ்ந்த பெரியவரான சுவாமி வடுக நம்பி இயத்தின ஸ்ரீ ராமானுஜ அஷ்டோத்தர சதநாம ஸ்தோத்திரம். ஸ்ரீராமானுஜயோகீந்திர க்ஷீர கைங்கர்யசாலினே நமோ வட்டுகபூர்ணாய மகனீய குணாப்தயே. रामानुजः पुष्कराक्षः यतीन्द्रः करुणाकरः। कान्तिमत्यात्मजः श्रीमान् लीलामानुषविग्रहः। सर्वशास्त्रार्थतत्त्वज्ञः सर्वज्ञः सज्जनप्रियः। नारायणकृपापात्रं श्रीभूतपुरनायकः। अनघो भक्तमन्दारः केशवानन्दवर्धनः। काञ्चीपूर्णप्रियसखः प्रणतार्तिविनाशनः। पुण्यसङ्कीर्तनः पुण्यः ब्रह्मराक्षसमोचकः। यादवापादिता पार्थवृक्षच्छेदकुटारकः। अमोघो लक्ष्मणमुनिः शारदाशोकनाशनः। निरन्तरजनाज्ञाननिर्मोचनविचक्षणः। वेदान्तद्वयसारज्ञः वरदायाम्बुदायकः। पराभिप्रायतत्त्वज्ञः यामुनाङ्गुलिमोचकः। देवराजकृपालब्ध षड्वाक्यार्थमहोदधिः। पूर्णार्यलब्धसन्मन्त्रः शौरिपादाब्जषट्पदः। त्रिदण्डधारी ब्रह्मज्ञः ब्रह्मज्ञानपरायणः। रङ्गेशकैङ्कर्यरतः विभूतिद्वयनायकः। गोष्ठीपूर्णकृपालब्ध मन्त्रराजप्रकाशकः। वररङ्गानुकम्पात्त द्राविडाम्नायपारगः। मालाधरार्यसुज्ञात द्रविडाम्नाय तत्त्वधीः। चतुस्सप्ततिशिष्याढ्यः पञ्चाचार्यपदाश्रयः। प्रपीतविषतीर्थाम्भः प्रकटीकृतवैभवः। प्रणतार्तिहराचार्य दत्तभिक्षैकभोजनः। पवित्रीकृतकूरेशः भागिनेयत्रिदण्डकः। कूरेशदाशरथ्यादि चरमार्थप्रदायकः। रङ्गेश वेङ्कटेशादि प्रकटीकृतवैभवः। देवराजार्चनरतः मूकमुक्तिप्रदायकः। यज्ञमूर्तिप्रतिष्ठाता मन्त्रदो धरणीधरः। वरदाचार्य सद्भक्तः यज्ञेशार्तिविनाशकः। अनन्ताभीष्टफलदः विठ्ठलेन्द्रप्रपूजितः। श्रीशैलपूर्णकरुणालब्ध रामायणार्थकः। प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः। व्याससूत्रार्थतत्त्वज्ञः बोधायनमतानुगः। श्रीभाष्यादिमहाग्रन्थकारकः कलिनाशनः। अद्वैतमतविच्छेत्ता विशिष्टाद्वैतपारगः। कुरङ्गनगरी पूर्णमन्त्ररत्नोपदेशकः। विनाशिताखिलमतः शेषीकृतरमापतिः। पुत्रीकृतशठारातिः शठारात्युर्णमोचकः। भाषादत्तहयग्रीवः भाष्यकारो महायशाः। पवित्रीकृतभूभागः कूर्मनाथप्रकाशकः। श्रीवेङ्कटाचलाधीश शङ्खचक्रप्रदायकः। श्रीवेङ्कटेशश्वशुरः श्रीरमासखदेशिकः। कृपामात्रप्रसन्नार्यः गोपिकामोक्षदायकः। समीचीनार्यसच्छिष्यः सत्कृतो वैष्णवप्रियः। कृमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः। अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः। श्रीभक्तग्रामपूर्णेशः विष्णुवर्धनरक्षकः। बौद्धध्वान्तसहस्रांशुः शेषरूपप्रदर्शकः। नगरीकृतवेदाद्रिः दिल्लीश्वरसमर्चितः। नारायणप्रतिष्ठाता सम्पत्पुत्रविमोचकः। सम्पत्कुमारजनकः साधुलोकशिखामणिः। सुप्रतिष्ठितगोविन्दराजः पूर्णमनोरथः। गोदाग्रजो दिग्विजेता गोदाभीष्टप्रपूरकः। सर्वसंशयविच्छेत्ता विष्णुलोकप्रदायकः। अव्याहतमहद्वर्मा यतिराजो जगद्गुरुः। एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयाद्वापि सर्वान् कामानवाप्नुयात्। यदान्ध्रपूर्णेन महात्मनेदं स्तोत्रं कृतं सर्वजनावनाय। तज्जीवभूतं भुवि वैष्णवानां बभूव रामानुजमानसानाम्। इति श्री रामानुज अष्टोत्तरशतनामस्तोत्रं समाप्तम्। சுவாமி ராமானுஜரையே தமக்கு தெய்வமாகக் கொண்டு வாழ்ந்த பெரியவரான சுவாமி வடுகநம்பி இயத்தின ஸ்ரீ ராமானுஜ அஷ்டோத்தர சதநாம ஸ்தோத்திரம். श्रीरामानुजयोगीन्द्र क्षीरकैङ्कर्यशालिने नमो वटुकपूर्णाय महनीय गुणाब्धये। रामानुजः पुष्कराक्षः यतीन्द्रः करुणाकरः कान्तिमत्यात्मजः श्रीमान् लीलामानुषविग्रहः। सर्वशास्त्रार्थतत्त्वज्ञः सर्वज्ञः सज्जनप्रियः। नारायणकृपापात्रं श्रीभूतपुरनायकः। अनघो भक्तमन्दारः केशवानन्दवर्धनः। काञ्चीपूर्णप्रियसखः प्रणतार्तिविनाशनः। पुण्यसङ्कीर्तनः पुण्यः ब्रह्मराक्षसमोचकः। यादवापादितापार्थवृक्षच्छेदकुटारकः। अमोघो लक्ष्मणमुनिः शारदाशोकनाशनः। निरन्तरजनाज्ञाननिर्मोचनविचक्षणः। वेदान्तद्वयसारज्ञः वरदायाम्बुदायकः। पराभिप्रायतत्त्वज्ञः यामुनाङ्गुलिमोचकः। देवराजकृपालब्ध षड्वाक्यार्थमहोदधिः। पूर्णार्यलब्धसन्मन्त्रः शौरिपादाब्जषट्पदः। त्रिदण्डधारी ब्रह्मज्ञः ब्रह्मज्ञानपरायणः। रङ्गेशकैङ्कर्यरतः विभूतिद्वयनायकः। गोष्ठीपूर्णकृपालब्ध मन्त्रराजप्रकाशकः। वररङ्गानुकम्पात् द्राविडाम्नायपारगः। मालाधरार्यसुज्ञात द्रविडाम्नाय तत्त्वधीः। चतुस्सप्ततिशिष्याढ्यः पञ्चाचार्यपदाश्रयः। प्रपीतविषतीर्थाम्भः प्रकटीकृतवैभवः। प्रणतार्तिहराचार्य दत्तभिक्षैकभोजनः। पवित्रीकृतकूरेशः भागिनेयत्रिदण्डकः। कूरेशदाशरथ्यादि चरमार्थप्रदायकः। रङ्गेश वेङ्कटेशादि प्रकटीकृतवैभवः। देवराजार्चनरतः मूकमुक्तिप्रदायकः। यज्ञमूर्तिप्रतिष्ठाता मन्त्रदो धरणीधरः। वरदाचार्य सद्भक्तः यज्ञेशार्तिविनाशकः। अनन्ताभीष्टफलदः विठ्ठलेन्द्रप्रपूजितः। श्रीशैलपूर्णकरुणालब्ध रामायणार्थकः। प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः। व्याससूत्रार्थतत्त्वज्ञः बोधायनमतानुगः। श्रीभाष्यादिमहाग्रन्थकारकः कलिनाशनः। अद्वैतमतविच्छेत्ता विशिष्टाद्वैतपारगः। कुरङ्गनगरी पूर्णमन्त्ररत्नोपदेशकः। विनाशिताखिलमतः शेषीकृतरमापतिः। पुत्रीकृतशठारातिः शठारात्युर्णमोचकः। भाषादत्तहयग्रीवः भाष्यकारो महायशाः। पवित्रीकृतभूभागः कूर्मनाथप्रकाशकः। श्रीवेङ्कटाचलाधीश शङ्खचक्रप्रदायकः। श्रीवेङ्कटेशश्वशुरः श्रीरमासखदेशिकः। कृपामात्रप्रसन्नार्यः गोपिकामोक्षदायकः। समीचीनार्यसच्छिष्यः सत्कृतो वैष्णवप्रियः। त्रिमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः। अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः। श्रीभक्तग्रामपूर्णेशः विष्णुवर्धनरक्षकः। बौद्धध्वान्तसहस्रांशुः शेषरूपप्रदर्शकः। नगरीकृतवेदाद्रिः दिल्लीश्वरसमर्चितः। नारायणप्रतिष्ठाता सम्पत्पुत्रविमोचकः सम्पत्कुमारजनकः साधुलोकशिखामणिः सुप्रतिष्ठितगोविन्दराजः पूर्णमनोरथः गोदाग्रजो दिग्विजेता गोदाभीष्टप्रपूरकः सर्वसंशयविच्छेत्ता विष्णुलोकप्रदायकः अव्याहतमहद्वर्मा यतिराजो जगद्गुरुः। एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम् यः पठेत् शृणुयाद्वापि सर्वान् कामानवाप्नुयात्। यदान्ध्रपूर्णेन महात्मनेदं स्तोत्रं कृतं सर्वजनावनाय तज्जीवभूतं भुवि वैष्णवानां बभूव रामानुजमानसानाम्। इति श्री रामानुज अष्टोत्तरशतनामस्तोत्रं समाप्तम्। சுவாமி ராமானுஜரையே தமக்கு தெய்வமாகக் கொண்டு வாழ்ந்த பெரியவரான சுவாமி வடுகநம்பி இயத்தின ஸ்ரீ ராமானுஜ அஷ்டோத்தர சதநாம ஸ்தோத்திரம். ஸ்ரீராமானுஜயோகீந்திர க்ஷீர கைங்கர்யசாலினே நமோ வட்டுகபூர்ணாய மகனீய குணாப்தயே. ராமானுஜः புஷ்கராக்ஷः यतीन्द्रः करुणाकरः कान्तिमत्यात्मजः श्रीमान् लीलामानुषविग्रहः सर्वशास्त्रार्थतत्त्वज्ञः सर्वज्ञः सज्जनप्रियः नारायणकृपापात्रं श्रीभूतपुरनायकः अनघो भक्तमन्दारः केशवानन्दवर्धनः काञ्चीपूर्णप्रियसखः प्रणतार्तिविनाशनः पुण्यसङ्कीर्तनः पुण्यः ब्रह्मराक्षसमोचकः यादवापादितापार्थवृक्षच्छेदकुटारकः अमोघो लक्ष्मणमुनिः शारदाशोकनाशनः निरन्तरजनाज्ञाननिर्मोचनविचक्षणः वेदान्तद्वयसारज्ञः वरदायाम्बुदायकः पराभिप्रायतत्त्वज्ञः यामुनाङ्गुलिमोचकः देवराजकृपालब्ध षड्वाक्यार्थमहोदधिः पूर्णार्यलब्धसन्मन्त्रः शौरिपादाब्जषट्पदः त्रिदण्डधारी ब्रह्मज्ञः ब्रह्मज्ञानपरायणः रङ्गेशकैङ्कर्यरतः विभूतिद्वयनायकः गोष्ठीपूर्णकृपालब्ध मन्त्रराजप्रकाशकः वररङ्गानुकम्पात् द्राविडाम्नायपारगः मालाधरार्यसुज्ञात द्रविडाम्नाय तत्त्वधीः चतुस्सप्ततिशिष्याढ्यः पञ्चाचार्यपदाश्रयः प्रपीतविषतीर्थाम्भः प्रकटीकृतवैभवः प्रणतार्तिहराचार्य दत्तभिक्षैकभोजनः पवित्रीकृतकूरेशः भागिनेयत्रिदण्डकः कूरेशदाशरथ्यादि चरमार्थप्रदायकः रङ्गेशवेङ्कटेशादि प्रकटीकृतवैभवः देवराजार्चनरतः मूकमुक्तिप्रदायकः यज्ञमूर्तिप्रतिष्ठाता मन्त्रदो धरणीधरः वरदाचार्यसद्भक्तः यज्ञेशार्तिविनाशकः। अनन्ताभीष्टफलदः विठ्ठलेन्द्रप्रपूजितः। श्रीशैलपूर्णकरुणालब्ध रामायणार्थकः। प्रपत्तिधर्मैकरतो गोविन्दार्यप्रियानुजः। व्याससूत्रार्थतत्त्वज्ञः बोधायनमतानुगः। श्रीभाष्यादिमहाग्रन्थकारकः कलिनाशनः। अद्वैतमतविच्छेत्ता विशिष्टाद्वैतपारगः। कुरङ्गनगरी पूर्णमन्त्ररत्नोपदेशकः। विनाशिताखिलमतः शेषीकृतरमापतिः। पुत्रीकृतशठारातिः शठारात्युर्णमोचकः। भाषादत्तहयग्रीवः भाष्यकारो महायशाः। पवित्रीकृतभूभागः कूर्मनाथप्रकाशकः। श्रीवेङ्कटाचलाधीश शङ्खचक्रप्रदायकः। श्रीवेङ्कटेशश्वशुरः श्रीरमासखदेशिकः। कृपामात्रप्रसन्नार्यः गोपिकामोक्षदायकः। समीचीनार्यसच्छिष्यः सत्कृतो वैष्णवप्रियः। क्रिमिकण्ठनृपध्वंसी सर्वमन्त्रमहोदधिः। अङ्गीकृतान्ध्रपूर्णाख्यः सालग्रामप्रतिष्ठितः। श्रीभक्तग्रामपूर्णेशः विष्णुवर्धनरक्षकः। बौद्धध्वान्तसहस्रांशुः शेषरूपप्रदर्शकः। नगरीकृतवेदाद्रिः दिल्लीश्वरसमर्चितः। नारायणप्रतिष्ठाता सम्पत्पुत्रविमोचकः। सम्पत्कुमारजनकः साधुलोकशिखामणिः। सुप्रतिष्ठितगोविन्दराजः पूर्णमनोरथः। गोदाग्रजो दिग्विजेता गोदाभीष्टप्रपूरकः। सर्वसंशयविच्छेत्ता विष्णुलोकप्रदायकः। अव्याहतमहद्वर्मा यतिराजो जगद्गुरुः। एवं रामानुजार्यस्य नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयाद्वापि सर्वान् कामानवाप्नुयात्। यदान्ध्रपूर्णेन महात्मनेदं स्तोत्रं कृतं सर्वजनावनाय। तज्जीवभूतं भुवि वैष्णवानां बभूव रामानुजमानसानाम्। इति श्री रामानुज अष्टोत्तरशतनामस्तोत्रं समाप्तम्।